ॐ ग्रीं शिवप्रसादसम्पन्नायै नमः ॐ ग्रीं शिवशैलकुमारिकायै नमः ॐ ग्रीं शिवानन्दरसार्णवायै नमः ॐ ग्रीं शिवान्धपुरवासिन्यै नमः ॐ ग्रीं शिवसाम्राज्यदायिन्यै नमः ॐ ग्रीं शिवानन्दरसाधारायै नमः ॐ ग्रीं शिवगौर्यै नमः ॐ ग्रीं शिवभोगदायै नमः ॐ ह्रीं ब्रह्मपूजितायै नमः ॐ ह्रीं दिव्यसुन्दर्यै नमः ॐ ह्रीं पद्मवासिन्यै नमः वेदस्वरूपायै नमः ॐ ह्रीं कुमारजनन्यै नमः ॐ ह्रीं बिन्दुस्वरूपिण्यै नमः ॐ ह्रीं शरणागतरक्षणायै नमः ॐ ह्रीं अनुग्रहप्रदायै नमः ॐ ह्रीं चन्द्रलेखाभिभूषितायै नमः ॐ क्रीं सर्वलोकवशङ्गर्यर्यर्यर्यर्यर्यर्यर्यर्यर्यर्यै नमः ॐ क्रीं सुरासुरनमस्कृतायै नमः ॐ ह्रीं मूलाधारगदायै नमः ॐ क्रीं सुषुम्नाद्वारमध्यगायै नमः ॐ ह्रीं चतुर्वर्कफलप्रदायै नमः ॐ क्रीमात्मारामायै नमः ॐ ह्रीं पञ्चदशाक्षर्यै नमः ॐ ह्रीं मणिपूरकसुन्दरायै नमः ॐ क्रीं आधारशक्तिरूपिण्यै नमः ॐ ग्रीं आर्द्रजनरक्षिण्यै नमः ॐ आर्यघनस्तुतायै नमः ॐ ह्रीं आर्यावर्दनिवासिन्यै नमः ॐ ह्रीं आद्यन्तशिवरूपायै नमः ॐ क्रीं आदितत्त्वप्रकाशायै नमः ॐ ग्रीं श्रीविद्यामन्त्ररूपायै नमः ॐ ग्रीं चतुर्वेदान्तवेद्यायै नमः ॐ ग्रीं श्यामलापीडवासायै नमः ॐ क्रीं महामायास्वरूपायै नमः ॐ ह्रीं रत्नमन्दिरवासायै नमः मल्लिकाधामभूषायै नमः ॐ ह्रीं मन्तायिनीस्वरूपायै नमः ॐ ह्रीं हारायै नमः ॐ ह्रीं शिवभामाङ्गस्थितायै नमः ॐ ह्रीं गजास्यगुहपालिन्यै नमः ॐ ह्रीं संसाररोगनाशिन्यै नमः ॐ क्रीं वीणागानप्रवीणायै नमः ॐ ह्रीं कोणत्रयनिविष्टायै नमः ॐ ह्रीं मूलमन्द्रस्वरूपायै नमः ॐ ह्रीं बुधदेहायै नमः ॐ क्रीं शिवशक्ति ऐक्यवेषायै नमः ॐ ह्रीं शाश्वतैश्वर्यसुपदायै नमः ॐ क्रीं तुषारगिरिनिवासिन्यै नमः ॐ क्रीं शिवमानसहंसिन्यै नमः ॐ क्रीं स्वर्णताडङ्गचोभितायै नमः ॐ क्रीं दारिमे बीजरदनायै ॐ क्रीं पटपत्रोदरायै नमः विग्रहायै नमः ॐ क्रीं सौन्दर्यगुणसंयुक्तायै नमः ॐ क्रीं जालन्द्रमहापीठायै नमः ॐ क्रीं पूर्णगिरिपीढवासिन्यै नमः ॐ क्रीं चतुष्षष्टिकलात्मिकायै नमः ॐ क्रीं सर्वदोषविनाशिन्यै नमः ॐ ह्रीं मन्दस्मितमुखाम्बुजायै नमः ॐ ह्रीं कल्याणनिलयायै नमः शुभलक्षणसम्पन्नायै नमः ॐ क्रीं शुभसौभाग्यनिलयायै नमः ॐ क्रीं दक्षात्परविनाशिन्यै नमः ॐ क्रीं सच्चित्कुटुम्बिन्यै नमः ॐ क्रीं सच्चिदानन्दलक्षणायै नमः ॐ क्रीं चन्द्रमण्डलवासिन्यै नमः ॐ இந்த வீடியோ உங்களுக்கு பிடிச்சிருந்தா லைக் பண்ணுங்க ஷேர் பண்ணுங்க கமெண்ட் பண்ணுங்க சப்ஸ்கிரைப் பண்ணுங்க அப்படியே கிளிக் பண்ணுங்க